प्रिय छात्राः, संस्कृतकक्षायां भवतां हार्दिकं स्वागतम् अस्ति। अद्य वयं शब्दविचारः इति पाठे हलन्तशब्दान् पठिष्यामः। नामशब्दस्य प्रथमभेदः अजन्तशब्दः इति अस्माभिः गतपाठे पठितः, तथापि तस्य सामान्यपरिचयम् अत्र अस्ति। अजन्तशब्दः यस्य शब्दस्य अन्ते स्वरः भवति सः शब्दः अजन्तः स्वरान्तः वा कथ्यते। अर्थात जिस शब्द के अंत में स्वर होते हैं वह शब्द अजंत या स्वरांत कहा जाता है। यथा बालक, लता, नदी, फल इत्यादयः। हलन्तशब्दः यस्य शब्दस्य अन्ते व्यञ्जनं भवति सः हलन्तशब्दः अर्थात व्यञ्जनान्तः भवति। हलन्त शब्द जिस शब्द के अंत में व्यंजन होता है वह हलंत शब्द या व्यंजनांत शब्द कहा जाता है। जैसे राजन, भवत, मनस, अस्मद, किम इत्यादयः। हलंत शब्दाः राजन नकारांत पुल्लिंग शब्दः। राजा, राजानौ, राजानः, राजानं, राजानौ, राज्ञः, राज्ञा, राजभ्यां, राजभिः, राज्ञे, राजभ्यां, राजभ्यः, राज्ञः, राजभ्यां, राजभ्यः, राज्ञः, राज्ञो, राज्ञां, राज्ञी, राजनी, राज्ञो, राजसु। हे राजन, हे राजानौ, हे राजानः। डबतु प्रत्ययान्त भवत शब्दः तकारांत पुल्लिंग शब्दः। भवान, भवन्तौ, भवन्तः, भवन्तं, भवन्तौ, भवतः, भवता, भवद्भ्यां, भवद्भिः, भवते, भवद्भ्यां, भवद्भ्यः, भवतः, भवद्भ्यां, भवद्भ्यः, भवतः, भवतोः, भवतां, भवती, भवतोः, भवत्सु। हे भवन, हे भवन्तौ, हे भवन्तः। राजन् भवत् शब्दयोः न तथा त अन्तिमौ वर्णौ स्त द्वे एव व्यञ्जने स्त। अतः द्वौ शब्दौ हलन्तशब्दौ भवतः। अत्र भवत शब्द डबतु प्रत्ययान्तः अस्ति, अतः संबोधनम् अस्ति। राजन शब्द के अंत में न और भवत शब्द के अंत में त वर्ण हैं और दोनों ही व्यंजन हैं, इसलिए ये दोनों हलंत शब्द कहे जाते हैं। डबतु प्रत्ययान्त भवत शब्दः तकारांत स्त्रीलिंग शब्दः। भवती, भवत्यौ, भवत्यः, भवतीं, भवत्यौ, भवतीः, भवत्याः, भवतीभ्यां, भवतीभिः, भवत्यै, भवतीभ्यां, भवतीभ्यः, भवत्याः, भवतीभ्यां, भवतीभ्यः, भवत्याः, भवत्योः, भवतीनां, भवत्यां, भवत्योः, भवतीषु। हे भवती, हे भवत्यौ, हे भवत्यः। अत्र भवत शब्दः डबतु प्रत्ययान्त शब्दः अस्ति, अतः अत्र संबोधनम् अस्ति। त्यदादेः भवत शब्दस्य संबोधनं न भवति, यद्यपि द्वयोः अर्थः समानः एव भवति। मनस् सकारांत नपुंसकलिंग शब्दः। मनः, मनसि, मनांसि, मनः, मनसि, मनांसि, मनसा, मनोभ्यां, मनोभिः, मनसे, मनोभ्यां, मनोभ्यः,
मनसः मनोभ्यां मनोभ्यः मनसः मनसोः मनसाम मनसी मनसोः मनस्सु हे मनः हे मनसी हे मनांसी। सर्वनाम हलंत शब्दाः अस्मद् अहम् आवां वयं माम् आवाम् अस्मान् मया आवाभ्याम् अस्माभिः मह्यम् आवाभ्याम् अस्मभ्यम् मत् आवाभ्याम् अस्मत् मम आवयोः अस्माकं मयि आवयोः अस्मासु। दकारांत युष्मत् शब्दः त्वं युवां यूयं त्वां युवां युष्मान् त्वया युवाभ्यां युष्माभिः तुभ्यं युवाभ्यां युष्मभ्यं त्वत् युवाभ्यां युष्मत् तव युवयोः युष्माकं त्वयि युवयोः युष्मासु। अस्मद् युष्मद् सर्वनाम शब्दयोः संबोधनं न भवति। एतयोः रूपाणि त्रिषु लिंगेषु समानमेव भवति। मकारांत किम शब्दः पुल्लिंगे कः कौ के कम कौ कान केन काभ्यां कई कस्मै काभ्यां केभ्यः कस्मात् काभ्यां केभ्यः कस्य कयोः केषां कस्मिन् कयोः केषु। किम शब्द स्त्रीलिंगे का के काः काम के काः कया काभ्यां काभिः कस्यै काभ्यां काभ्यः कस्याः काभ्यां काभ्यः कस्याः कयोः कासां कस्यां कयोः कासु। मकारांत सर्वनाम किम शब्द त्रिषु लिंगेषु भवति। किम सर्वनाम शब्दस्य संबोधनं न भवति। नपुंसकलिंगे प्रथमा किम के कानि द्वितीय विभक्ति किम के कानि शेष रूपाणि पुल्लिंगवत भवन्ति अर्थात नपुंसकलिंग में शेष रूप पुल्लिंग की तरह ही होते हैं। दकारांत तद शब्दः पुल्लिंगे सः तौ ते तम तौ तान तेन ताभ्यां तैः तस्मै ताभ्यां तेभ्यः तस्मात् ताभ्यां तेभ्यः तस्य तयोः तेषां तस्मिन् तयोः तेषु। तद शब्दः स्त्रीलिंगे सा ते ताः ताम ते ताः तया ताभ्यां ताभिः तस्यै ताभ्यां ताभ्यः तस्याः ताभ्यां ताभ्यः तस्याः तयोः तासां तस्यां तयोः तासु। दकारांत सर्वनाम तद शब्दः त्रिषु लिंगेषु भवति। तद सर्वनाम शब्दस्य संबोधनं न भवति। नपुंसकलिंगे प्रथमा विभक्ति तत् ते तानि द्वितीय विभक्ति तत् ते तानि शेष रूपाणि पुल्लिंगवत भवन्ति अर्थात नपुंसकलिंग में शेष रूप पुल्लिंग की तरह ही होते हैं। आज जो आपने इस पाठ में पढ़ा उससे संबंधित गृह कार्य आपको दिया जाएगा जिसको आपने अपनी टिप्पणी पुस्तिका में कॉपी में लिखना है। प्रश्न 1 राजन शब्दम अभ्यास पुस्तिकायाम लिखत। राजन शब्द को अपनी कॉपी में लिखिए। प्रश्न 2 अहम इति शब्दम बहुवचने लिखत। अहम इस शब्द को बहुवचन में लिखो। प्रश्न 3
मनः शब्दः अस्ति अजन्तः वा हलन्तः। मनः शब्द अजंत है अथवा हलंत है, यह आपने बताना है। प्रश्न 4, तत्शब्दस्य नपुंसकलिंगे प्रथमा विभक्ति लिखत। तत् शब्द की नपुंसकलिंग में प्रथमा विभक्ति लिखिए। प्रश्न 5, कस्मिन् इति शब्दम स्त्रीलिंगे लिखत। कस्मिन् इस शब्द को स्त्रीलिंग में लिखना है। प्रश्न 6, पद परिचयम देयम। पद परिचय दीजिए, शब्द का परिचय देना है आपने। जैसे त्वम युष्मत् शब्द प्रथमा विभक्ति एक वचनम। त्वम शब्द है, त्वम शब्द में युष्मत् शब्द है, प्रथमा विभक्ति में बनता है त्वम और एक वचन में बनता है। नीचे दिए गए शब्दों का भी आपने पद परिचय देना है। केशु सा मम भवती मनसा। आज इस पाठ में हमने हलंत शब्दों को पढ़ा। हलंत शब्द ऐसे शब्द जिनके अंत में व्यंजन हो, वे हलंत शब्द कहे जाते हैं। धन्यवाद।